ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुणकुबेरभैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छय मूर्छय मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकानमहिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण ज्वरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्माण्ड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुणकुबेरभैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय। नुद नुद अमूकं मारय मारय चूर्णय चूर्णय आवेशयावेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छज मूर्छज मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् महिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय विष्णु चक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्माण्ड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षोपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापरादि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमूकं मारय मारय चूर्णय चूर्णय आवेशयावेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छज मूर्छज मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन। विषं निर्विषं कुरु कुरु। लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय। शौलकान् महिं मर्दय मर्दय। मुख उत्पोत्पाटय। पात्रं पूरय पूरय। भूतभविष्यं यत्सर्वं कथय कथय। क्रन्त क्रन्त दह दह। पच पच मथ मथ। प्रमथ प्रमथ। घर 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 घर। ग्रासय ग्रासय। विद्रावय विद्रावय। उच्चाटय उच्चाटय। विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय। प्रविदं स्फोटय स्फोटय। सर्वशत्रून् मम वशं कुरु कुरु। पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय। कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय। पश्चिमदिशं स्तंभय स्तंभय। दक्षिणदिशं निधय निधय। उत्तरदिशं बन्धय बन्धय। ह्रीं ह्रीं ॐ बन्धय बन्धय। ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्माण्ड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापरादि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छय मूर्छय मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु। लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् महिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु। पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्मांड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलोक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छज मूर्छज मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् महिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय विष्णु चक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा। शरीरे सप्तद्वीपकृते ब्रह्माण्डविस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छज मूर्छज मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय विष्णु चक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृम्भिता शरीरे सप्तद्वीपकृते ब्रह्माण्डविस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये। सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुणकुबेरभैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छय मूर्छय मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् महिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण ज्वरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्मांड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलोक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुणकुबेरभैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय। ब्रह्मराक्षसानुच्चाटय उच्चाटय। भूत प्रेत पिशाचान् मूर्छज मूर्छज। मम शत्रुम् उच्चाटय उच्चाटय। शत्रून् चूर्णय चूर्णय। सत्यं कथय कथय। वृक्षेभ्यः सन्नाशय सन्नाशय। अर्कं स्तंभय स्तंभय। गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु। लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय। शौलकान् महिं मर्दय मर्दय। मुख उत्पोत्पाटय। पात्रं पूरय पूरय। भूतभविष्यं यत्सर्वं कथय कथय। क्रन्त क्रन्त दह दह। पच पच मथ मथ। प्रमथ प्रमथ। घर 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 घर। ग्रासय ग्रासय। विद्रावय विद्रावय। उच्चाटय उच्चाटय। विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय। प्रविदं स्फोटय स्फोटय। सर्वशत्रून् मम वशं कुरु कुरु। पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय। कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय। पश्चिमदिशं स्तंभय स्तंभय। दक्षिणदिशं निधय निधय। उत्तरदिशं बन्धय बन्धय। ह्रीं ह्रीं ॐ बन्धय बन्धय। ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्माण्ड विस्तारित स्तनयुगुले असीमुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छज मूर्छज मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु। लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् महिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह। पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय। विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु। पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय। ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्माण्ड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापरादि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छय मूर्छय मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु। लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् महिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय। विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु। पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय। ह्रीं ह्रीं ॐ। बन्धय बन्धय ज्वालामालिनी स्तम्भिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्मांड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलोक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छय मूर्छय मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् महिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय विष्णु चक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्मांड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी। बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थिमुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ मानय मानय नुद नुद अमोकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसानुच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छज मूर्छज मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः सन्नाशय सन्नाशय अर्कं स्तंभय स्तंभय गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय शौलकान् महिं मर्दय मर्दय मुख उत्पोत्पाटय पात्रं पूरय पूरय भूतभविष्यं यत्सर्वं कथय कथय क्रन्त क्रन्त दह दह पच पच मथ मथ प्रमथ प्रमथ घर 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 ग्रासय ग्रासय विद्रावय विद्रावय उच्चाटय उच्चाटय विष्णु चक्रेण वरुणपाशेन इन्द्रवज्रेण जिवरं नाशय नाशय प्रविदं स्फोटय स्फोटय सर्वशत्रून् मम वशं कुरु कुरु पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय पश्चिमदिशं स्तंभय स्तंभय दक्षिणदिशं निधय निधय उत्तरदिशं बन्धय बन्धय ह्रीं ह्रीं ॐ बन्धय बन्धय ज्वालामालिनी स्तंभिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्माण्ड विस्तारित स्तनयुगुले असीमुसल परशुतो रक्षोपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापरादि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलुक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे। अस्थे मुण्डकपालमालाभरणे। शीघ्रदक्षिणदिशि आगच्छ आगच्छ। मानय मानय। नुद नुद। अमूकं मारय मारय। चूर्णय चूर्णय। आवेशय आवेशय। त्रुट त्रुट। त्रोटय त्रोटय। स्फुट स्फुट। स्फोटय स्फोटय। महाभूतान् जृम्भय जृम्भय। ब्रह्मराक्षसान् उच्चाटय उच्चाटय। भूत प्रेत पिशाचान् मूर्छय मूर्छय। मम शत्रुम् उच्चाटय उच्चाटय। शत्रून् चूर्णय चूर्णय। सत्यं कथय कथय। वृक्षेभ्यः सन्नाशय सन्नाशय। अर्कं स्तम्भय स्तम्भय। गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु। लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय। शौलकान् महिं मर्दय मर्दय। मुख उत्पोत्पाटय। पात्रं पूरय पूरय। भूतभविष्यं यत्सर्वं कथय कथय। क्रन्त क्रन्त दह दह। पच पच मथ मथ। प्रमथ प्रमथ। घर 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 घर। ग्रासय ग्रासय। विद्रावय विद्रावय। उच्चाटय उच्चाटय। विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण ज्वरं नाशय नाशय। प्रविदं स्फोटय स्फोटय। सर्वशत्रून् मम वशं कुरु कुरु। पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय। कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय। पश्चिमदिशं स्तम्भय स्तम्भय। दक्षिणदिशं निधय निधय। उत्तरदिशं बन्धय बन्धय। ह्रीं ह्रीं ॐ बन्धय बन्धय। ज्वालामालिनी स्तम्भिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृम्भिता शरीरे सप्तद्वीपकृते ब्रह्माण्ड विस्तारित स्तनयुगुले असि मुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय हुं फट् स्वाहा। ॐ नमो भगवते चामुण्डे नरकङ्कघृदोलोक परिवारसहिते श्मशानप्रिये नररुधिरमांसं चरिभोजनप्रिये सिद्धविद्याधरवृन्दवन्दितचरणे ब्रह्मेश विष्णु वरुण कुबेर भैरवी भैरवप्रिये इन्द्रक्रोधविनिर्गतशरीरे द्वादशादित्यचन्द्रप्रभे अस्थि मुण्डकपालमालाभरणे शीघ्रदक्षिणदिशि आगच्छ आगच्छ। मानय मानय नुद नुद अमूकं मारय मारय चूर्णय चूर्णय आवेशय आवेशय त्रुट त्रुट त्रोटय त्रोटय स्फुट स्फुट स्फोटय स्फोटय महाभूतान् जृम्भय जृम्भय ब्रह्मराक्षसान् उच्चाटय उच्चाटय भूत प्रेत पिशाचान् मूर्छय मूर्छय मम शत्रुम् उच्चाटय उच्चाटय शत्रून् चूर्णय चूर्णय सत्यं कथय कथय वृक्षेभ्यः। सन्नाशय सन्नाशय। अर्कं स्तम्भय स्तम्भय। गरुडपक्षिपातेन विषं निर्विषं कुरु कुरु। लीलाङ्गालय वृक्षेभ्यः परिपातय परिपातय। शौलकानमहिं मर्दय मर्दय। मुख उत्पोत्पाटय। पात्रं पूरय पूरय। भूतभविष्यं यत्सर्वं कथय कथय। क्रन्त क्रन्त दह दह। पच पच मथ मथ। प्रमथ प्रमथ। घर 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 घर। ग्रासय ग्रासय। विद्रावय विद्रावय। उच्चाटय उच्चाटय। विष्णुचक्रेण वरुणपाशेन इन्द्रवज्रेण ज्वरं नाशय नाशय। प्रविदं स्फोटय स्फोटय। सर्वशत्रून् मम वशं कुरु कुरु। पातालं पर्यन्तरिक्षम् आकाशग्रहम् अनायानय। कराली विकराली महाकाली रुद्रशक्ते पूर्वदिशं निरोधय निरोधय। पश्चिमदिशं स्तम्भय स्तम्भय। दक्षिणदिशं निधय निधय। उत्तरदिशं बन्धय बन्धय। ह्रीं ह्रीं ॐ बन्धय बन्धय। ज्वालामालिनी स्तम्भिनी मोहिनी मुकुट विचित्रकुण्डलनागादि वासुकी कृतहार भूषणे मेखला चन्द्रार्कहास प्रभञ्जने विद्युत्स्फुरित स आकाश अट्टहासे निलय निलय हुं फट् फट् विजृभिदा शरीरे सप्तद्वीपकृते ब्रह्माण्ड विस्तारित स्तनयुगुले असीमुसल परशुतो रक्षुपाशहलेषु वीरान् शमय शमय। सहस्रबाधु परापराधि शक्ति विष्णु शरीरे शंकर हृदयेश्वरी बगलामुखी सर्वदुष्टान् विनाशय विनाशय। हुं फट् स्वाहा।